अथ 45 सर्गः। ह्रियमाणा तु वैदेही कञ्चिन्नाथमपश्यति। ददर्श गिरिशृङ्गस्थान् पञ्चवानरपुङ्गवान्। तेषाम् मध्ये विशालाक्षी कौशेयम् कनकप्रभम्। उत्तरीयम् वरारोहा शुभान्याभरणानि च। मुमोच यदि रामाय शंसेयुरिति भामिनी। वस्त्रमुत्सृज्य तन्मध्ये निक्षिप्तम् सह भूषणम्। सम्भ्रमात्तु दशग्रीवस्तत्कर्म च न बुद्धवान्। पिङ्गाक्षास्ताम् विशालाक्षीम् नेत्रैरनिमिषैरिव विक्रोशन्तीम् तदा सीताम् ददृशुर्वानरोत्तमाः। स च पम्पामतिक्रम्य लङ्कामभिमुखः पुरीम्। जगाम मैथिलीम् गृह्य रुदतीम् राक्षसेश्वरः। ताम् जहारसु संहृष्टो रावणो मृत्युमात्मनः। उत्सङ्गेनैव भुजगीम् तीक्ष्णदंष्ट्राम् महाविशाम्। वनानि सरितः शैलान् सरांसि च विहाय सा। सक्षिप्रम् समतीयाय शरश्चापादिवच्युतः। तिमिनक्रनिकेतम् तु वरुणालयमक्षयम्। सरिताम् शरणम् गत्वा समतीयाय सागरम्। सम्भ्रमात् परिवृत्तोर्मीरुद्धमीनमहोरगः। वैदेह्याम् ह्रियमाणायाम् बभूव वरुणालयः। अन्तरिक्षगता वाचः ससृजुश्चारणास्तदा। एतदन्तो दशग्रीव इति सिद्धास्तथा ब्रुवन्। स तु सीताम् विचेष्टन्तीमङ्केनादाय रावणः। प्रविवेश पुरीम् लङ्काम् रूपिणीम् मृत्युमात्मनः। सोऽभिगम्य पुरीम् लङ्काम् सुविभक्तमहापथाम्। संरूढकक्ष्याम् बहुलाम् स्वमन्तः पुरमाविशत्। तत्र तामसि तापाङ्गीम् शोकमोहसमन्विताम्। निदधे रावणः सीताम् मयो मायामिवासुरीम्। अब्रवीच्च दशग्रीवः पिशाचीर्घोरदर्शनाः। यथा नैनाम् पुमान् स्त्रीवा सीताम् पश्यत्यसम्मतः। मुक्तामणिसुवर्णानि वस्त्राण्याभरणानि च। यद्यदिच्छेत्तदैवास्यादेयम् मच्छन्दतो यथा। या च वक्ष्यति वैदेहीम् वचनम् किञ्चिदप्रियम्। अज्ञानाद्यदि वा ज्ञानान्न तस्या जीवितम् प्रियम्। तथोक्त्वा राक्षसीस्तास्तु राक्षसेन्द्रः प्रतापवान्। निष्क्रम्यान्तः पुरात् तस्मात् किम् कृत्यमिति चिन्तयन्। तदर्शाष्टौ महावीर्यान् राक्षसान् पिशिताशनान्। सतान् दृष्ट्वा महावीर्यो वरदानेन मोहितः। उवाच तानिदम् वाक्यम् प्रशस्य बलवीर्यतः। नानाप्रहरणाः क्षिप्रमितो गच्छत सत्वराः। जनस्थानम् हतस्थानम् भूतम् पूर्वम् खरालयम्। तत्रास्यताम् जनस्थाने शून्ये निहत राक्षसे। पौरुषम् बलमाश्रित्य त्रासमुत्सृज्य दूरतः। बहुसैन्यम् महावीर्यम् जनस्थाने निवेशितम्। सदूषणखरम् युद्धे निहतम् रामसायकैः। ततः क्रोधो ममापूर्वो धैर्यस्योपरिवर्धते। वैरम् च सुमहज्जातम् रामम् प्रति सुदारुणम्। निर्यातयितुमिच्छामि तच्च वैरम् महारिपोः। न हि लप्स्याम्यहम् निद्रामहत्वा संयुगे रिपुम्। तम् त्विदानीमहम् हत्वा खरदूषणघातिनम्। रामम् शर्मोपलप्स्यामि धनम् लब्ध्वेव निर्धनः। जनस्थाने वसद्भिस्तु भवद्भिराममाश्रिता। प्रवृत्तिरुपनेतव्या किम् करोतीति तत्त्वतः। अप्रमादाच्च गन्तव्यम् सर्वैरेव निशाचरैः। कर्तव्यश्च सदा यत्नो राघवस्य वधम् प्रति। युष्माकम् तु बलम् ज्ञातम् बहुशोरणमूर्धनि। अतश्चास्मिन् जनस्थाने मया यूयम् निवेशिताः। ततः प्रियम् वाक्यमुपेत्य राक्षसा महार्थमष्टावभिवाद्य रावणम्।
विहाय लङ्काम् सहिताः प्रतस्थिरे यतो जनस्थानमलक्ष्य दर्शनाः ततस्तु सीतामुपलभ्य रावणः सुसम्प्रहृष्टः परिगृह्य मैथिलीम् प्रसज्य रामेण च वैरमुत्तमम् बभूव मोहान्मुदितः स रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 45 सर्गः।